జాకట్లో ఉన్న బంగారాన్ని విడిపించి ఆ రోజున మార్కెట్ ధర కట్టి మిగిలిన డబ్బును మీకు అందిస్తుంది కొమ్మూరీ గోల్డ్ కృపానిధి बजे जगत उत्पत्ति करते चा स्थिति संहार तवे भवनाश विमुक्ताय तत्ता ते नमोस्तु ते कर्पूरकान्तिदेहाय ब्रह्म मूर्ति धराय च वेदशास्त्र परिज्ञाय दत्तात्रेय नमोऽस्तु ते ह्रस्वदीर्घकृतस्थूला नाम गोत्र विवर्जिता पञ्चभूतैकलिताय त्रेय नमोऽस्तु ते यज्ञभोक्त्रे च यज्ञाय यज्ञरूपहराय च यज्ञप्रियाय सिद्धाय दत्तात्रेय नमोऽस्तु ते దిగంబరాయ దివ్యాయ దివ్య రూప ధరాయ సదోదిత పరం బ్రహ్మా దాత్రే నమోస్తుతి జింబూ ద్వీపే మహాక్షేత్రే మాత నివా di सत्यरूप सदाचारा सत्यधर्मपरायणा सत्याशय परोक्षाया दत्तात्रेय नमोऽस्तु ते शूलहस्त पराक्षरस्वरूपाय परात् परा पराय च दत्त मुक्तिपरस्तोत्रा दत्तात्रेय नमोऽस्तु ते दत्तविद्याय लक्ष्मीशा दत्तस्यात्मस्वरूपिणी गुणनिर्गुण दत्तात्रेय नमोऽस्तु ते शत्रुनाशकरं स्तोत्रं ज्ञानविज्ञानदायकं सर्वपापप्रशमनं दत्तात्रेय नमोऽस्तु ते कीर्तितम् जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोग जगत् उत्पत्तिकर्त्रे च स्थिति संहारहे तवे भवनाश विमुक्ताय दत्तात्रेय ते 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 कर्पूरकान्तिदेहाय ब्रह्ममूर्ति धराय च वेदशास्त्रपरिज्ञाय दत्ता ते नमोऽस्तु ते ह्रस्वदीर्घकृतस्थूला नाम गोत्र विवर्जिता पञ्चभूतैकलीपाय दत्तात्रेय नमोऽस्तु ते यज्ञभोक्त्रे च यज्ञाय यज्ञरूपहराय च यज्ञप्रियाय सिद्धाय दत्तात्रेय नमोऽस्तु ते स्तु ते भोगालयाय भोगाय योगयोग्याय धारिणे छितेन्द्रियादितज्ञाय दत्ता नमोऽस्तु ते दिगम्बराय दिव्याय दिव्यरूप धराय च महाक्षेत्रे माता पुरनिवासिने जयमानसतां देव दत्तात्रेय ते भिक्षाटनं गृहे ग्रामे पात्रं हेममयं करे नाना भिक्षा दत्तात्रेय नमोस्तुते अवधूत सदानन्दा परब्रह्म स्वरूपिणे विदेहदेहरूपाया दत्ताते य नमोऽस्तु ते सत्यरूप सदाचारा सत्यद्धर्मपरायणा सत्याश्रय परोक्षाय दत्तात्रेय नमोऽस्तु ते शूलहस्त गदापाणि वनमाला सुखन् धरा यज्ञसूत्रधर ब्रह्मन् दत्तात्रेय नमोऽस्तु ते क्षराक्षरस्वरूपाय दत्तस्यात्मस्वरूपिणे दत्तस्यात्मस्वरूपिणी रूपाय दत्तात्रेय नमोऽस्तु ते शत्रुनाशकरं स्तोत्रं ज्ञानविज्ञानदायकं सर्वपापप्रशमनं दत्तात्रेय नमोऽस्तु ते तम